जय दिन भीम दिनविशेष भीमसूर्याचा नऊ ऑगस्ट एकोणीसशे छप्पन डॉक्टर बाबासाहेब यांनी राजगृह मुंबई येथे मास्टर कृष्णराव फुलंब्रिकर यांच्या आवाजात केले पाहूया आपण हाच तो ओरिजिनल आवाज जय भीम नमो तस भगवतो वरहतु संवासंबुधस शिलानि पाणाति पाता मेरमणि शिखा पदं समारयामि पाणाति पाता का पदम् समार्यामि सुमित्रा वेरमणिखा पदम् समारयामि मुसावारा वेरमणि शिखा पदम् समारयामि वेरमणिखा पदम्

रेश चरत भिकवे चारिकम् बहुजनहिताय बहुजन सुखाय लोकानुकम्पाय अत्थाय हिताय सुखाय देवमनुसारणम् देशेथ भित् कवे धमम् आर्य मध्ये कल्याणम् पर्योसान कल्याणम् साथम् संव्यञ्जनम् केवल परिपूर्णम् परिशुद्धम् ब्रह्मचर्यम् प्रकाशेथ सपपापस्य अकरणम् कुशलस्य उपसम्पदा सचित्पर्योदपनम् एतम् बुद्धानशासनम् धम्मं चरे सुचरितं न तम् दुश्चरितम् चरे धम्मचारी सुखं सेति अस्मिन् लोके परम् इत न तावता यावता बहु यो च न धम्मं कार्येण पश्यति

शरणं गच्छामि द्वितीयं विभुद्धम् शरणं गच्छामि